अपि चेत् सु दुः आचारः भजते माम् अनन्यभाक् साधुः एव सः मन्तव्यः सम्यक् व्यवसितः हि सः। अपि चेत् सुदुराचारो। अपि चेत् सुदुराचारो। भजते मामनन्यभाक्। भजते मामनन्यभाक्। साधुरेव समन्तव्यः। साधुरेव समन्तव्यः। सम्यग्व्यवसितो हि सः। सम्यग्व्यवसितो हि सः। अपि चेत् सुदुराचारो भजते मामनन्यभाक्। अपि चेत् सुदुराचारो भजते मामनन्यभाक्। साधुरेव समन्तव्यः सम्यग्व्यवसितो हि सः। साधुरेव समन्तव्यः सम्यग्व्यवसितो हि सः। अपि चेत् सुदुराचारो भजते मामनन्यभाक्। साधुरेव समन्तव्यः सम्यग्व्यवसितो हि सः। अपि चेत् सुदुराचारो भजते मामनन्यभाक्। साधुरेव समन्तव्यः सम्यग्व्यवसितो हि सः। क्षिप्।